नमामीश्वरं सच्चिदानन्दरूपं लसत्कुण्डलं गोकुले व्रजमानं यशोदाभियालोकलाघवमानं परामृष्ट अत्यन्ततद्रुतगोप्या रुदन्तं मुहुर्नेत्रयुगं मृजन्तं कराम्बुजयुग्मेन साकं प्रमेतं मुहुश्वासकम्पत्रिरकाङ्ककण्ठं स्थितग्रैव दामोदरा भक्तिवधम् इति दृक्सलीलावीरानन्दकुण्डे स्वघसं निमञ्जतम् आख्यापयन्तं तदीयश्रिताङ्गेषुर्भक्तिर्जितत्वं पुनः प्रेम तत्सतं तत्सति वृन्दे।